श्री राम नमो नमः पठ धातोः एकैकशः सर्वेषां लकाराणां रूपाणि पठामः। लट् लकारः पठति पठतः पठन्ति पठसि पठतः पठथ पठामि पठावः पठामः। लंग लकारः अपठत अपठताम अपठन अपठः अपठतम अपठत अपठम अपठाव अपठाम। लोट लकारः पठतु पठताम पठन्तु पठ पठतम पठत पठानि पठाव पठाम। विधिलिंग लकारः पठेत पठेताम पठेयुः पठेह पठेतम पठेत पठेयम पठेव पठेम। ऋट् लकारः पठिष्यति पठिष्यतः पठिष्यन्ति पठिष्यसि पठिष्यथः पठिष्यथ पठिष्यामि पठिष्यावः पठिष्यामः।